शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम् सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। इदानीं वयं भगवद्गीतायाः अष्टादशाध्यायं पश्यामः। अष्टादशाध्याये यत्तु कामेप्सु न कर्म साहङ्कारेण वा पुनः इत्येव एतावत्पर्यन्तम् आगतम्। चतुर्विंशतितमः श्लोकः। विषयः कः इत्युक्ते ज्ञानस्य त्रैविध्यमुक्तं श्रीकृष्णेन। ज्ञानं त्रिविधम् गुणभेदतः। कस्मात् त्रिविधम् इत्युक्ते गुणभेदतः। सात्विकं ज्ञानं, राजसं ज्ञानं, तामसं ज्ञानम् इति त्रिविधं वर्तते। सात्विकं ज्ञानं कथं वर्तते? सर्वत्र एकत्वं पश्यति, यूनिटी इन् डैवर्सिटी इति वदामः खलु। एवं सर्वेषु भूतेषु सर्वभूतेषु ऐक्यं पश्यति। तादृशं ज्ञानं सात्विकं ज्ञानमिति। यत्र विभज्य विभज्य डिवैड एंड रूल इति वदन्ति खलु। विभज्य विभज्य वशीकुरु इति दृष्टिः वर्तते। तादृशी दृष्टिः अथवा तादृशं ज्ञानं राजसं ज्ञानमिति। किम् इत्तु नानाभावान् पृथग्विधान् पृथक्त्वेन तु पश्यति, पृथक्त्वेन पश्यति, तत् ज्ञानं राजसं ज्ञानम्। अनन्तरं च तामसं ज्ञानं कथं भवति इत्युक्ते कमपि अभिप्रायं वा कमपि विश्वासं वा मनसि स्वीकृत्य तदेव सत्यम्, अन्यत् सर्वमपि असत्यं, सर्वम् असत् इति यत् यत् जानाति, तादृशी दृष्टिः तामसी दृष्टिः अथवा तामसं ज्ञानम् इति तत्र उक्तमस्ति। कृत्स्नवत् एकस्मिन् कार्ये एव, एकस्मिन् देहे वा, एकस्मिन् वस्तुनि वा, एकस्मिन् फिलासफि, एकस्मिन् ऐडियालजि मध्ये वा, एकस्मिन् विश्वासे वा, इर्रेशनल् अपि अतत्त्वार्थवत् अल्पञ्च सम्यक् न पश्यति। कृत्स्नं यत् यत् नित्यम् अनन्तं वर्तते, तत् नित्यम् अनन्तं वस्तु न पश्यति, अल्पमेव पश्यति। अल्पमेव दृष्ट्वा सः एतदेव सर्वम्, एतावदेव सर्वम्, एतावानेव आत्मा, एतावानेव ईश्वरः इत्येवं सः चिन्तयति। तत् ज्ञानं तामसं ज्ञानम्। अनन्तरं कर्मत्रैविध्यम् उक्तम्। कर्मत्रैविध्यम् इत्युक्ते यत् कर्म नियतं सङ्गरहितं कृतं। नियतम् इत्युक्ते नित्यकर्म, सङ्गरहितं यत् कृतं, रागद्वेषविहाय यत् कर्म कृतं, एवमेव अफलप्रेप्सुना कृतं कर्म, तादृशं कर्म सात्विकं कर्म इति उक्तम्। अफलप्रेप्सु इत्युक्ते अफलाकाङ्क्षी। फलप्रेप्सुः, प्रेप्सुः इत्युक्ते प्राप्तुम् इच्छा खलु प्रेप्सा, प्रेप्सुः। अफलप्रेप्सुः इत्युक्ते फलप्राप्तिविषये तस्य आसक्तिः नास्ति इति। प्रायः ज्ञानी वा अथवा कर्मयोगी वा इति। ज्ञानी कर्मयोगी द्वयोः अपि अत्र एते श्लोकाः तत्र युज्यन्ते एवम्। अनन्तरं यत् चतुर्विंशतितमश्लोके कामेप्सुना साहङ्कारेण अहमेव एतत् कार्यं कर्तुं समर्थः, अन्ये जनाः न असमर्थाः, अहमेव पण्डितः, अहमेव महायाज्ञिकः इत्येवं सः आत्मनः श्लाघं करोति, आत्मश्लाघं करोति। तादृशः तादृक् कर्म किं राजसं कर्म इति उदाहरणम्। इदानीम् अस्माभिः तामसं कर्म कथं भवति इति द्रष्टव्यम्। तामसं कर्म पञ्चविंशतितमश्लोके श्रीनिवास कृपया पठतु। तथैव आचार्य। अनुबन्धं क्षयं हिंसाम् अनपेक्ष्य च पौरुषम् मोहदारभ्यते कर्म यत्तत्तामसमुच्यते। मोहाद् आरभ्यते कर्म यत् तत् तामसमुच्यते। अत्र शब्दाः पदविभागः एवम्। अनुबन्धम्, ते सर्वे शब्दाः द्वितीय एकवचन शब्दाः। अनुबन्धम्, अनुबन्धः, अनुबन्धम् द्वितीय एकवचनं। क्षयं, क्षयः, क्षयं, हिंसां, हिंसा, हिंसाम्, अनपेक्ष्य, न अपेक्ष्य च पौरुषं, मोहात् आरभ्यते कर्म यत् तत् तामसम् उच्यते। यत् कर्म मोहाद् आरभ्यते, यत् कर्म
अनुबन्धम् अनपेक्ष्य क्षयम् अनपेक्ष्य हिंसाम् अनपेक्ष्य पौरुषम् अनपेक्ष्य एतत् सर्वं न पश्यति। तु तु झटिति कार्ये प्रसक्तो भवति, झटिति कार्ये प्रसक्तो भवति, आत्मनः सामर्थ्यं न पश्यति, तस्य फलं कथं भविष्यति इति न चिन्तयति, कर्मणः फलं कथं भवेत्, अहं परेषां हिंसां परेषां पीडां करोमि वा अथवा करिष्यामि वा इति न चिन्तयति, क्षयं शक्तेः क्षयं न चिन्तयति, धनस्य क्षयं न चिन्तयति, एवं सर्वमपि अनपेक्ष्य इत्युक्ते न अपेक्ष्य अर्थात अनालोच्य अनालोचित कर्मकारी अनालोचित कर्मकारी अयम मनुष्यः। अनुबन्धम् अनुबन्धम् अनु इत्युक्ते अनुपश्चात् इति, अनुपश्चात् बध्नाति इति अनुबन्धः खलु, अनुपश्चात् बध्नाति, कथं बध्नाति इत्युक्ते कर्मफलं दत्वा बध्नाति, अर्थात कर्मफलम्, अनुबन्धम् इत्युक्ते फलं, कर्मणः फलं कथं भविष्यति, उत्तमं भविष्यति वा अधमं भविष्यति वा, प्राणिनां पीडा भविष्यति वा इति, आत्मनः पीडा भविष्यति वा इत्यपि न चिन्तयति। एवमेव क्षयं क्षयं न पश्यति, क्षयम् इत्युक्ते शक्तेः क्षयः इति लिखन्ति शङ्कराचार्याः, शक्तिक्षयः धनक्षयो वा इति, शक्तेः क्षयः धनक्षयः, आत्मनः शक्तिं न जानाति, एवमेव धनं मम समीपे पर्याप्तं धनं वर्तते वा एतत् कार्यं समापयितुम् इति तदपि न पश्यति। एवमेव हिंसां हिंसां न पश्यति, प्राणिनां पीडां करोमि वा, कथं आत्मनः पीडा भविष्यति वा, आत्मनः हिंसा भविष्यति वा इत्येवं न पश्यति। अनेके जनाः एवं भवन्ति। उदाहरणतया इदानीन्तनकाले मनुष्याः, न केवलं मनुष्याः अपि, अनेके देशाः अपि एवमेव कुर्वन्ति, अनेके देशाः अपि अन्य देशानां देशानाम् उपरि आक्रमणं कर्तुं इच्छन्ति खलु। ते तत्र गत्वा किं पश्यन्ति, आत्मनः पीडां न पश्यन्ति, स्वस्य देशस्य जनाः एव अनेके जनाः म्रियन्ते, परदेशस्य शत्रुदेशस्य जनाः अपि अनेके जनाः म्रियन्ते, एतत् सर्वं न पश्यन्ति। एवमेव धनक्षयं कथं भवति इति न चिन्तयन्ति। तत्र देशे किं किं भवति, तत्र सर्वत्र भोजनमपि न लभ्यते, तत्र किमपि सौकर्यं न लभ्यते, तथापि युद्धे प्रवृत्तः। एवं न केवलं मनुष्याः अपि तु देशाः अपि एवमेव कुर्वन्ति। अनपेक्ष्य अनालोच्य च पौरुषं, पौरुषम् इत्युक्ते तेलुगुभाषायां पौरुषम् इत्युक्ते फेरोसिटी इति इत्यस्मिन् अर्थे उपयुक्तः वर्तते। पौरुषम्, ओह् पौरुषमस्ति तस्य मनुष्यः इति, मनुष्यस्य इति। परन्तु पौरुषम् इति संस्कृतभाषायां पुरुषकारः इति वदामः। पुरुषकारः इत्युक्ते प्रयत्नम्, आत्मनः सामर्थ्यम् इति पौरुषम् इत्युक्ते आत्मनः सामर्थ्यम्। उदाहरणतया यदि युद्धं कर्तुम् इच्छति चेत् मम बलं किं शत्रोः बलं किम् इति ज्ञातव्यमस्ति खलु, नो द एनिमी इति वदन्ति। प्रथमं युद्धात् प्राक् किं ज्ञातव्यम् इत्युक्ते शत्रोः बलं ज्ञातव्यम्, आत्मनः बलं ज्ञातव्यम् इति तत्र नियमः। एवं मम सामर्थ्यं किं, न केवलं सामर्थ्यम् अपि तु कानि कानि साधनानि अपेक्षितानि, कियत् धनम् अपेक्षितम् इत्येतत् सर्वमपि द्रष्टव्यं भवति। एतत् सर्वमपि न पश्यति। अनन्तरं च किम्, मोहात् आरभ्यते कर्म, मुहुः वैचित्ये इति धातुः खलु, मुहुः वैचित्ये इति, अर्थात् स्थितिः वस्तुस्थितिं न जानाति, समस्यां न सम्यक् न ईक्षते अथवा न सम्यक् आलोचयति, न सम्यक् चिन्तयति वा, एवं मोहात्, मोहेन प्रयुक्तः, अर्थात् वस्तुस्थितिं न जानाति, वस्तुस्थितिः काचित् भवति, अस्य मनुष्यस्य मनसि अन्या भावना वर्तते, एवं मोहात् अविवेकतः इति, अविवेकतः, विवेकः नास्ति, विवेकं न कृतवान् इति, मोहात् आरभ्यते कर्म, मोहाद् आरभ्यते कर्म, यत् कर्म मोहाद् आरभ्यते इति, कर्मणि प्रयोगः, यत् कर्म मोहात् आरभ्यते, अनुबन्धम् अनपेक्ष्य आरभ्यते, क्षयम् अनपेक्ष्य, क्षयम् अनालोच्य आरभ्यते, एवमेव हिंसाम् अनालोच्य आरभ्यते, पौरुषम् अनालोच्य आरभ्यते इति तत्र हेतवः, अनेके हेतवः उक्ताः, कति हेतवः, अनुबन्धं क्षयं हिंसां पौरुषं मोहः, एवं पञ्च हेतवः उक्ताः अत्र।
अनुबन्धम् अचिन्तयन् करोति चेदपि तामसं कर्म भवति। क्षयम् अचिन्तयन् कर्म आरभते चेदपि तदपि तामसं कर्म भवति। एवमेव हिंसाम् अनपेक्ष्य हिंसाम् अचिन्तयन् कार्यं करोति चेदपि तदपि किं तामसं कार्यं कर्म भवति। एवं पौरुषं मोहाद् आरभ्यते कर्म यत् तत् तामसम् उच्यते। हिंसा इति शब्दस्य शारीरं हिंसा अपि भवतु मानसं हिंसा अपि भवतु। शारीरं हिंसा प्राणिनां साक्षात् हननम् इत्यादिकं। मानसम् इत्युक्ते अपमाननम् इत्यादि अथवा दूषणं अत्यन्तं तीव्रवाक्यैः दूषणम् इत्यादिकं सर्वमपि तत्र हिंसा शब्देन। तामसकर्मणः फलं किं भवति इत्युक्ते मनुष्यः पतितो भवति। उत्तमं कर्म सात्विकं कर्म सात्विकं कर्म एव मनुष्यस्य उद्धरणाय युक्तः भवति, युक्तः अथवा समर्थं भवति। अत्र तामसं कर्म मनुष्यस्य पतनाय एव भवति इति ज्ञातव्यम्। अनन्तरम् इदानीं कर्ता अपि गुणभेदतः त्रिविधः इत्युक्तः खलु। ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः इति श्रीकृष्णेन उक्तं। ज्ञानं कर्म च कर्ता च इति। ज्ञानं त्रिविधम् उक्तं, कर्म त्रिविधम् उक्तम्। इदानीं कर्ता अपि त्रिविधः इति तत्र सात्विककर्ता कथं भवति, राजसकर्ता कथं भवति, तामसकर्ता कथं भवति इति वक्तव्यम् इदानीम्। इदानीं तत् पश्यामः। अनन्तरश्लोकं पठतु श्रीनिवास। मुक्तसङ्गो नहं वादी। तथैव आचार्य। मुक्तसङ्गो न संवादी धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते। मुक्तसङ्गः अनहं वादी धृत्युत्साहसमन्वितः इति समासः। धृत्या उत्साहेन च समन्वितः इति। धृत्या उत्साहेन च समन्वितः धृत्युत्साहसमन्वितः। धृतिः शब्दस्य अर्थः कः? उत्साह इति सामान्य एव शब्दः। धृत्या च उत्साहेन च समन्वितः युक्तः इति। सिद्ध्यसिद्ध्योः निर्विकारः। सिद्ध्यसिद्ध्योः इति एक एव समासः। सिद्धि असिद्धि द्वयोः अपि सिद्ध्यसिद्ध्योः, सिद्धौ च असिद्धौ च इति। सिद्धौ च असिद्धौ च सिद्ध्यसिद्ध्योः निर्विकारः। एवं भूतः कर्ता सात्विकः उच्यते। सात्विकः कर्ता इत्युक्ते सत्त्वगुणेन प्रयुक्तः, सत्त्वगुणेन युक्तः कर्ता कथं भवति? मुक्तसङ्गः भवति इति। मुक्तसङ्गः इत्युक्ते अत्र शङ्कराचार्याणां भाष्ये मुक्तः सङ्गः येन इति लिखन्ति ते। मुक्तः सङ्गः येन इति। सङ्गः मुक्तः तेन, अर्थात् तस्मिन् विषये अभिसन्धिः नास्ति, अभिनिवेशः नास्ति। ओ मम प्रीतिकरं कर्म एतत्, मम प्रीतिकरं कर्म एतत्, अहम् एतत् कर्म करिष्यामि, अन्यत् कर्म न करिष्यामि। तत्र प्रीतिः प्रीतिः इति किमपि न भवति। अर्थात् अप्रीतिः अपि न भवति। प्रीतिः न भवति इत्युक्ते अप्रीतिः भवति इति न चिन्तनीयम्। अप्रीतिः अपि न भवति। टोटल् न्यूट्रल् इति वदामः खलु आङ्ग्लभाषायाम्। एवम् इदं मम कर्म अथवा अयं मम धर्मः आचरणीयः इत्येवं बुद्ध्या कर्माणि करोति। तदेव अत्र ज्ञातव्यम्। मुक्तसङ्गः मुक्तसङ्गः इत्युक्ते कर्मयोगी भवितुमर्हति, ज्ञानी अपि भवितुमर्हति। ज्ञानी चेत् सर्वाणि कर्माणि यद्यपि करोति चेदपि तत्र सङ्गः नास्ति। सर्वाणि कर्माणि करोति चेदपि सङ्गः नास्ति। अत्र कर्मयोगी अपि ज्ञानाभ्यासं करोति इति कारणात् तत्र किं मुक्तसङ्गित्वं तत्रापि वर्तते। फलाभिसन्धिरहितः एव कर्माणि करोति खलु। अतः कर्मयोगी अपि भवितुमर्हति, ज्ञानी अपि भवितुमर्हति इति। कर्तृत्वाभिमानरहितः। कर्तृत्वाभिमानं कदा न भवति इत्युक्ते यदि ज्ञानी भवति चेत् कर्तृत्वाभिमानः न भवति इति। मुक्तसङ्गः अनहंवादी। पूर्वश्लोकेषु अहंवादी इति शब्दस्य अर्थः दृष्टः। अहंवादी इत्युक्ते गर्वी इति। महान् गर्वी वर्तते। ओ अहमेव अस्मिन् कार्ये समर्थः
इत्येवं गर्वी अहम् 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 इति शब्दः सर्वत्र वदति, सर्वत्र प्रकटयति, अहम् एतत् कृतवान्, अहम् एतत् कृतवान् इत्येवं प्रकटयति खलु, आत्मनः कार्याणि सर्वाणि अपि प्रकटयति। एवं एतत् सर्वमपि आसुरसम्पत्, अहंवादित्वम् आसुरी सम्पदेव। अत्र अयं सात्विककर्ता कथं वर्तते इत्युक्ते अनहंवादी वर्तते, न अहंवादी अनहंवादी इति। अनहंवादी एवमेव धृत्युत्साहसमन्वितः, धृत्या समन्वितः, उत्साहेन च समन्वितः। धृति इत्युक्ते धैर्यं, धैर्यं। यद्यपि कश्चित् विघ्नः मध्ये आगच्छति चेदपि विघ्नेन भर्तृहरेः सुभाषितम् एकं वर्तते खलु, आरभ्यते न खलु विघ्नभयेन नीचैः, आरभ्य विघ्ननिहताः विरमन्ति मध्याः इति। आरभ्यते न खलु विघ्नभयेन नीचैः कर्माणि न, कर्म नारभ्यते। नीचैः अर्थात् नीचैः जनैः कर्म न आरभ्यते खलु विघ्नभयेन, ओ विघ्नं भविष्यति, विघ्नं भविष्यति इति। आरभ्य विघ्ननिहताः विरमन्ति मध्याः, पद्याः कीदृशं किं कुर्वन्ति, विघ्ननिहताः, विघ्नेन निहताः, ओ एतत् विघ्नः जातः, अहं न कर्तुं पारयामि इति चिन्तया त्यजन्ति, कर्माणि त्यजन्ति। विघ्नैः मुहुर्मुहुः प्रतिहन्यमानाः प्रारब्धमुत्तमगुणान् अपरित्यजन्ति इति तत्र धृतिः कथं भवति इति तत्र धृतेः उत्तमं वर्णनं कृतं भर्तृहरिणा। एवं भर्तृहरेः सुभाषितं तत्र वर्तते खलु, तत्र धृति शब्दस्य अर्थः ततः ज्ञातव्यः। यद्यपि विघ्नः भवति तथापि भयं विना, निरुत्साहं विना उत्साहेन कार्ये प्रयुक्तो भवति, कर्माणि कर्माणि करोति। धृति उत्साहः, उत्साहः इत्युक्ते उद्यमः, उद्यमशीली भवति, सर्वदा उत्साहेन भवति। यदि वयं तत्र रामायणे पश्यामः चेत् तत्र रामस्य वर्णनं तथैव कृतं, धृत्या उत्साहेन च समन्वितः, सर्वदा उत्साहेन समन्वितः इति। धृत्युत्साह समन्वितः, समन्वितः, सम्यक् अन्वितः, सम्यक् युक्तः, सर्वदा युक्तः इति। धृत्युत्साह समन्वितः। एवं सिद्ध्यसिद्ध्योः निर्विकारः, कर्म सिद्धिः भवति। अस्माकं जनाः सामान्यतया किं भवति अस्माकं स्थितिः, यदि कार्यसिद्धिः भवति चेत् हर्षः भवति, हर्षविषादौ। सिद्ध्यसिद्ध्योः निर्विकारः इत्युक्ते सिद्धिः चेत्, कार्यसिद्धिः चेत् हर्षप्राप्तिः। हर्षप्राप्तिः इत्युक्ते वदनविकासः, वदनविकासः इति वदामः, मुखविकासः, स्मैल् आगच्छति। एवं मुखविकासः दृश्यते खलु। यदि कश्चित् उत्तमं कर्म सिद्ध्यते चेत् किं भवति, मुखविकासः भवति, वदनविकासः इति। एवमेव किम् असिद्धिः, कार्यस्य असिद्धिः भवति चेत् विषादः, शोक हर्ष विषादौ खलु, सिद्ध्यसिद्ध्योः फलभूतौ हर्ष विषादौ खलु। एवं विषादः, असिद्धौ असिद्धौ किं भवति, विषादः भवति। विषादः इत्युक्ते सद् धातुः, तत्र विषीदन्तमिदं वाक्यम् इति श्रीकृष्णेन उक्तं खलु। एवं विषीदन्, एवं एवम् एकस्मिन् स्थले उपविश्य अहं किमपि न कर्तुं शक्नोमि इति म्लानत्वं, मुखस्य म्लानत्वं, खिन्नत्वम् इति वदन्ति, मुखस्य खिन्नत्वं, खिन्नमुखः म्लानमुखः इति वदामः। म्लानमुखः, मुखः खिन्नमुखः इत्येवं भवति। मुखे एवं म्लानत्वं खिन्नत्वं दृश्यते, विषादस्य चिह्नं तत्। सिद्ध्यसिद्ध्योः निर्विकारः, विकारः इत्युक्ते मनसि, मनसि विकारः भवति खलु। तत्र तदेव वर्णितं खलु, धीरः विकारहेतौ सति न विक्रियन्ते येषां न चेतांसि त एव धीराः इति उक्तं खलु। ते एव धीराः के इत्युक्ते विकारहेतौ सति, यद्यपि विकारहेतुः वर्तते पुरतः, तथापि मनः विकारं न प्राप्नोति। एवं भूताः जनाः धीराः इति। अत्रापि अयं धीरः सिद्ध्यसिद्ध्योः निर्विकारः, अर्थात् सिद्ध्यसिद्ध्योः हर्षशोकरहितः इति, हर्षविषादरहितः इति, हर्षविषादरहितः वा इति। अयं मम धर्मः इति कर्माणि करोति,
अत्र अर्जुनस्य विषये अपि अर्जुनाय खलु एतत् सर्वमपि एष उपदेशः सर्वमपि सर्वोऽपि उपदेशे किम् उपदेशस्य अनन्तरं किं करणीयम् अर्जुनेन यदि हतो वा प्राप्स्यसे स्वर्गं जित्वा वा भोक्ष्यसे महीम् इति श्रीकृष्णेन यथा उक्तं सिद्धिः वा असिद्धिः वा अयं मम धर्मः इति अधर्मस्य निर्मूलनं मम धर्मः इति क्षत्रधर्मः कः इत्युक्ते अधर्मस्य निर्मूलनमेव क्षत्रधर्मः एवम् अर्जुनेन किं करणीयम् इदानीम् अयं मम मम धर्मः मया आचरणीयः सिद्धिः भवेत् वा असिद्धिः भवेत् वा इति निर्विकारो भूत्वा निर्विकारः इत्युक्ते हर्षविषादरहितो भूत्वा हर्षविषादरहिते रहितो भूत्वा तदा कर्म करणीयम् हर्षविषादरहितेन भूत्वा इति वा कर्म करणीयं भवति इति मनसः विकारं विना कर्म आचरणीयम् इति अत्र विषयः कर्ता तादृशः कर्ता सात्विकः उच्यते तादृशः कर्ता सात्विकः इति उच्यते सात्विकः इत्युक्ते सत्त्वगुणेन युक्तः इति इदानीं रा राजसः कर्ता कथं भवति इति द्रष्टव्यं राजसः कर्ता सात्विककर्ता अत्र दुष्टः सिद्ध्यसिद्ध्योः निर्विकारः अत्र शङ्कराचार्याणां भाष्ये एकं वाक्यं वर्तते केवलं शास्त्रप्रमाणेन प्रयुक्तः शास्त्रम् एवं वदति क्षत्रियस्य मम अयं धर्मः मया एतत् करणीयम् इति शास्त्रं वदति शास्त्रप्रमाणेन प्रयुक्तः धैर्येण उत्साहेन करणीयः इति शास्त्रप्रमाणं वर्तते अतः मया अयं धर्मः आचरणीयः इत्येवम् अयं मम धर्मः इति बुद्ध्या सः कर्माणि करोति इति अनन्तरश्लोकं पठतु श्रीनिवास तथैव आचार्य रागी कर्मफलप्रेप्सुः लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः रागी कर्मफलप्रेप्सु के रागी कर्मफलप्रेप्सुः इति एक एव शब्दः लुब्धः हिंसात्मकः अशुचिः हर्षशोकान्वितः इति एक एव समासः हर्षशोकान्वितः हर्षेण च शोकेन च अन्वितः अर्थात् सिद्धौ कर्मसिद्धौ हर्षः कर्म सिद्धौ शोकः इति हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः सुलभाः शब्दाः एव पूर्वोक्तस्य विरोधेन रागी प्रथमं सात्विकजनस्य कथं भवति सात्विकजनः मुक्तसङ्गः भवति रागः न वर्तते रागद्वेषौ विना कर्माणि आरभते एतत् कर्म मम इष्टं कर्म एतत् कर्म मम इष्टं नास्ति इत्येवं न करोति तथा सः धर्मः अयं मम धर्मः इति कृत्वा करोति परन्तु अत्र रागी यस्मिन् कर्मणि रागः वर्तते तत् कर्म एव करोति रागी कर्मफलम् आसक्तिः वर्तते फलाभिसन्धिः अपि वर्तते रागः अस्य अस्ति इति रागी खलु एवं सङ्गः पैशनेट् आङ्ग्लभाषायां पैशनेट् ओ मम पैशन् वर्तते अस्मिन् विषये मम पैशन् वर्तते रागः वर्तते इति रजोगुणस्य सम्बन्धी खलु रागः इत्युक्ते रजोगुणसम्बन्धी एव रागः रागी कर्मफलप्रेप्सुः प्रेप्सा प्राप्तुम् इच्छा खलु प्रेप्सुः कर्मफलप्रेप्सी फलार्थी इति फलं कर्मफलम् इच्छति कर्मफलार्थी लुब्धः हिंसात्मकः लुब्धः लुब्धशब्दस्य शङ्कराचार्याः लिखन्ति परद्रव्येषु सञ्जाततृष्णः इति लिखन्ति ते लुब्धः रागी रागस्य अस्ति इति कर्मफलार्थी लुब्धः परद्रव्येषु सञ्जाततृष्णः यदि तस्य समीपे धनं वर्तते तथापि परद्रव्येषु परधनं सर्वमपि अत्यन्तं प्रीत्या स्वीकरोति परद्रव्येषु सञ्जाततृष्णः तस्य धनं स्वीकरणीयं तस्य धनः स्वीकरणीयम् इति अधुनातनकाले देशाः अपि एवमेव कुर्वन्ति तस्मिन् देशे एते एते विषय एते एते सन्ति तानि स्वीकरणीयानि अस्मिन् देशे एते विषयाः सन्ति तानि स्वीकरणीयानि इति अत्र देशाः अपि एवमेव चिन्तयन्ति अत एव लोके अशान्तिः वर्तते खलु एवं परद्रव्येषु सञ्जाततृष्णः एवमेव
तीर्थादौ स्वद्रव्य अपरित्यागी तीर्थादौ तीर्थः इत्युक्ते न केवलं पुण्यक्षेत्राणि न केवलं पुण्यक्षेत्राणि तत्र तिरुपति गच्छति अथवा काशीं प्रति गच्छति तत्र देवालये तत्र किमपि धनं दातव्यं भवति अथवा अथवा अर्चकाय किमपि धनं दातव्यं भवति तस्मिन् सन्दर्भे किमपि धनं त्यक्तुं नेच्छति पाकेट् तः किमपि धनं तत्र बहिः आनेतुं न इच्छति तीर्थादौ स्वद्रव्य अपरित्यागी तीर्थं नाम अत्र उक्तं न केवलं क्षेत्रम् अपि तु उत्तमजनाः अपि उदाहरणतया तत्र गुरोः समीपं गच्छति गुरोः समीपं गत्वा गुरोः समीपं तूष्णीं रक्तहस्तेन नोपेयात् इति लिखितमस्ति खलु राजानं पण्डितं गुरुम् इति वा कश्चित् श्लोकः वर्तते गुरोः समीपं यदा गच्छति तदा रिक्तहस्तेन न गन्तव्यमिति एवमेव कस्मिंश्चित् गृहे बालाः सन्ति बालानां कृते किमपि मोदकानि वा किमपि तत्र तत्र गन्तव्यम् एवमेव काचित् गर्भिणी नारी वर्तते चेदपि तत्रापि किमपि किमपि हस्ते गृहीत्वा एव गन्तव्यम् एवमेव गुरोः समीपं गुरोः समीपे एवं एवमेव केचन जनाः अस्माकं गृहं प्रति आगच्छन्ति कश्चित् उत्तमजनः आगच्छति तस्य सत्कारः करणीयः कश्चित् उत्तमजनः इत्युक्ते कश्चित् गुरुः वा गुरुतुल्यः वा आगच्छति अथवा पण्डितः आगच्छति किञ्चिदिव यथाशक्ति तस्य सम्मानं करणीयम् इत्यादि विषयेषु अत्यन्तं लुब्धः भवति इति अथवा उत्तमं कार्यं कश्चित् करोति तस्मै किञ्चित् दातव्यं भवति कश्चित् यज्ञः किमपि यज्ञं करोति अथवा किमपि उत्तमं कार्यं करोति तस्मिन् विषये किञ्चित् दातव्यं खलु बहवः ददति अपि ददति अत एव प्रपञ्चः चलति एव प्रपञ्चस्य चलनं किञ्चित् वर्तते कस्मादित्युक्ते उत्तमजनाः सन्ति लोके इतोपि बहवः उत्तमजनाः सन्ति इति कारणेन एव प्रपञ्चस्य गतिः वर्तते एवं लुब्धः परद्रव्यमिच्छति धर्मार्थमपि स्वद्रव्यं न त्यजेत् धर्मार्थमपि अन्यत्र अन्यत्र व्याख्यायां किम् उदाहरणतया यज्ञं करोति यज्ञसमये दक्षिणा दातव्या खलु दक्षिणां दातुं नेच्छति दक्षिणां दातुं नेच्छति इदानीन्तनकाले तदपि पश्यामः तत्र काचित् पूजा भवति गृहे सत्यनारायणव्रतं वा किमपि व्रतं भवति अद्य शुक्रवासरः अद्य धनं न दीयते अस्माकं नियमः वर्तते पुरोहितः तत्र घण्टाद्वयपर्यन्तं वा घण्टात्रयपर्यन्तं वा तत्र कार्यं कृतवान् अनन्तरं सः तस्मै किमपि धनं दातव्यमेव दक्षिणा दातव्या एव भवति परन्तु इदानीं शुक्रवासरः अद्य अस्माभिः धनं न दीयते अस्मिन् दिने पुनः आगच्छन्तु इति वा वदन्ति एतादृशाः जनाः अपि वर्तन्ते इदानीम् एवं तत्र किं तामसाः जनाः एव मोहाः किं तामसाः जनाः कथं वर्तन्ते इदानीमेव दृष्टं खलु तामसम् अतत्त्वार्थवद् अल्पञ्च अहैतुकं किमपि अहैतुकम् इर्रेशनल् थिङ्किङ्ग् तत्र मनसि कृत्वा कार्याणि कुर्वन्ति ते लुब्धः हिंसात्मकः हिंसा आत्मनः हिंसा परेषां हिंसा हिंसात्मकः हिंसा आत्मा यस्य सः इति हिंसा आत्मा इत्युक्ते स्वभावः हिंसा एव तस्य स्वभावः हिंसा परपीडनमेव तस्य स्वभावः एतादृशाः जनाः भवन्ति हिंसात्मकः अशुचिः इत्युक्ते बाह्यशौचम् अभ्यन्तरशौचमिति द्विधा चिन्तयामः खलु बाह्यशौचं न केवलम् आभ्यन्तरशौचम् इत्युक्ते मनसः शौचं बाह्यशौचम् इत्युक्ते न केवलं शरीरस्य शुचित्वं मनसु वाचिकं तपः इति अस्माभिः दृष्टम् एवं वाचिकम् अशौचमपि भवितुमर्हति एवं
शुचिः शुचित्वं बाह्य अभ्यन्तर शुचित्वं शरीरस्य शुचित्वं न केवल एवमेव मनसः शुचित्वं वाचां शुचित्वम् इत्यपि एवं हिंसात्मकः अशुचिः हर्षशोकान्वितः हर्षेण शोकेन च अन्वितः युक्तः इति यदा किमपि फलसिद्धिः भवति अथवा इष्टप्राप्तौ हर्षः यदि कश्चित् फलसिद्धिः भवति काचित् फलसिद्धिः भवति चेत् हर्षं प्राप्नोति नो चेत् विषादं प्राप्नोति इति शोकान्वितः अनिष्टप्राप्तौ वा इष्टविषयस्य वियोगे वा अनिष्टप्राप्तिः अथवा इष्टविषयस्य वियोगः द्वयोः अपि हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अशुचिः अशुचि इति शब्दस्य अन्यायेन धनसङ्ग्रहं कृतवान् इति कारणात् तस्य धनमपि किम् अपवित्रं भवति इति रामसुखदास महाशयः लिखन्ति अत्र रामसुखदास महाशयस्य व्याख्या हिन्दीभाषायां वर्तते खलु ते लिखन्ति यः कश्चित् अन्यायेन धनं सम्पादयति तत्र तस्य धनमपि अपवित्रं भवति इति तत्र अशुचित्वं कथं वर्तते इत्युक्ते तस्य धनमपि अशुचिः तदेव वदामः खलु यदुच्छिष्टम् अभोज्यं यद्वा दुश्चरितं मम इति कश्चित् मन्त्रः वर्तते सर्वं पुनन्तु मामापो असतां च प्रतिग्रह स्वः असतां प्रतिग्रहः असत्पुरुषेभ्यः वयं किमपि धनं स्वीकृतवन्तः अज्ञात्वा एव ज्ञात्वा न स्वीकुर्वन्ति परन्तु अज्ञात्वा यदि कुत्रचित् धनं प्राप्तं चेत् तस्य किं तस्य पापस्य मार्जनं भवतु इति मन्त्रः वर्तते एवं शुचित्वम् अत्र अशुचित्वं कथम् इत्युक्ते अधर्ममार्गेण अन्यायेन धनसम्पादनं कृतवान् इति एवम् अत्र किं दृष्टं रजोगुणे अपि हिंसा वर्तते तमोगुणे अपि हिंसा भविष्यति अग्रिमश्लोके तमोगुणे अपि हिंसा भविष्यति रजोगुणे रागवशात् हिंसा तमोगुणे तु मोहवशात् ज्ञानवशात् अविवेकतः मूर्खत्ववशात् हिंसा भवति इदानीं समयः वर्तते वा समयः जातः इति मन्ये अद्य त्रयः श्लोकाः पठिताः एतावत्पर्यन्तं कश्चित् प्रश्नः वर्तते वा श्रीनिवास रागी धन्यवादाः कर्मफलं आचार्य पुरुषः प्रश्नः नास्ति आचार्य माध्याह्निकसन्ध्या सूर्योपस्थान मन्त्रः अस्ति सूर्योपस्थानमन्त्र ॐ सूर्योपस्थानमन्त्र आपः पुनन्तु पृथिवीं पृथिवी पूता पुनातु माम् पुनन्तु ब्रह्मणस्पतिर्ब्रह्म पूता पुनातु माम् यदुच्छिष्टमभोज्यं यद्वा दुश्चरितं मम दुश्चरितं मम सर्वं पुनन्तु सर्वं मामापो पुनन्तु सदाच्च मामापो सतां प्रतिग्रह च प्रतिग्रहभ्यो कुस्वाहा। स्वाहा उत्तमम् भवान् तु वेदाध्यायी हा? धन्यवादाः इदानीम् अत्र विरमामः हरिः ओम् धन्यवादाः तत्सत् आचार्य।